अखंडम सच्चिदानंदम अवांगमनसगोचरम आत्मानम अखिलाधारम आश्रये भीष्ट सिद्धये। श्री गुरुभ्यो नमः। संप्रति वयम् वेदांत सारस्य तद्व्याख्यान भूतायाः विद्वन मनोरंजनी टीकायाश्च अध्ययने प्रवृत्तास्म। सर्वेभ्यः अत्र स्वागतम्। वेदांत सारस्य योयम् मंगलश्लोकः उक्तः तस्य सुलभम् अर्थम् आदौ ज्ञात्वा पश्चात् व्याख्याने गमिष्यामः। अखण्डः भेदरहितः सच्चिदानन्दस्वरूपः यः आत्मा स च अवाङ्मनसगोचरः वाचां मनसश्च अविषयः तम् आत्मानम् अखिलाधारम् अखिलस्य प्रपञ्चस्य कारणत्वात् अखिलाधारः तम् आत्मानम् अभीष्ट सिद्धये अभीष्टं शास्त्रार्थज्ञानं तस्य सिद्धये प्राप्तये आश्रये अनुसंधानं करोमि स्मरणं करोमि इति परमात्मस्वरूपं ध्यात्वा ग्रंथस्य आरंभः जातः। तत्र व्याख्यानकारः स्वीयं मंगलश्लोकं आचरन्ति। सत्यं ज्ञानमनन्तं परिपूर्णानंद विग्रहं रामं प्रत्यञ्चं अनृत विश्वस्थित्यप्ययं वंदे। इष्टदेवताभूतं भगवन्तं श्रीरामं ध्यात्वा अग्रे वाणी काय मनोभिः श्रीगुरु विद्यागुरून् नमस्कृत्य वेदांतसारटीकां कुर्वे श्रद्धावशाद् यथा बुद्धि। अनेन श्लोकेन स्वस्य कर्तव्यं प्रतिजानीते व्याख्यानकारः वेदांतसारस्य टीकां कुर्वे रचयामि इति प्रतिज्ञां कृत्वा अग्रे गच्छति। तत्र पंक्तयः एवं वर्तन्ते। चिकीर्षितस्य ग्रंथस्य अविघ्नपरिसमाप्ति प्रचयगमन शिष्टाचारपरिपालनफलं विशिष्ट शिष्टाचारान्वित स्मृतिपरिकल्पित श्रुतिबोधिताक श्रुतिबोधित कर्तव्यताकं स्वाभिमत देवता तत्वानुसंधानात्मकं मंगलम आचरति अखंडेत्यादि श्लोकेन। ग्रंथकारः वेदांत सारस्य कर्ता मंगलम आरचयति। किमर्थं मंगलम आरचयति इति व्याख्यानकारः स्फुटीकुर्वन्ति। चिकीर्षितः योयं कर्तुम् इष्टः ग्रंथः तस्य अविघ्नपरिसमाप्तिः निर्विघ्नपरिसमाप्त्यर्थं मंगलम आचर्यते इति न्यायशास्त्रे प्रसिद्धम्। तत्र विघ्नध्वंसो वा समाप्तिर्वा मंगलस्य फलम्। अतः अविघ्नपरिसमाप्ति प्रचयगमन ग्रंथस्य निर्विघ्नतया अग्रेसारणं शिष्टाचारपरिपालनफलं। शिष्टाचारः वर्तते ग्रंथादौ मंगलम् आचरणीयम् इति शिष्टाः सर्वे तथैव मंगलम् आरचय्य ग्रंथे प्रवर्तन्ते। अतः शिष्टाचारपरिपालनमपि मंगलस्य फलम्। विशिष्ट शिष्टाचारान्वित स्मृति परिकल्पित श्रुतिबोधित कर्तव्यताकं शिष्टाः वेदानुसारिणः निर्विघ्नपरिसमाप्त्यर्थं मंगलम् आरचनीयं। तत्र का वा श्रुतिर्वर्तते? साक्षात् श्रुतिः कापि नोपलभ्यते, किन्तु स्मृत्या श्रुतिः अनुमेया भवति। स्मृतिः का इति चेत् शिष्टाः एवम् आचरन्ति चेत् शिष्टाचारेण स्मृतिः अनुमेया, स्मृत्या श्रुतिः अनुमेया। अतः व्याख्यानकाराः वदन्ति विशिष्टाः ये शिष्टाः तेषाम् आचारः तेषाम् आचारेण अनुमिता या स्मृतिः स्मृत्या परिकल्पिता या श्रुतिः तया मंगलं कर्तव्यत्वेन बोधितम्। अतः श्रुतिबोधितकर्तव्यताकम् इदञ्च पदं मंगलस्य विशेषणम्। एवं श्रुतिबोधितकर्तव्यताकं मंगलाचरणं स्वाभिमतदेवता
तत्वानुसंधानात्मकम् स्वस्य अभिमता अभीष्टाया देवता तत् देवता तत्त्वं तस्य अनुसंधानं स्मरणं तद्रूपं इदं मंगलाचरणं तत्र आशीरूपं नमस्क्रियारूपं वस्तुनिर्देशरूपं इति मंगलं त्रिविधं प्रसिद्धं तेषां मध्ये इदं मंगलं स्वस्य अभीष्ट अनुसंधानात् अभीष्ट देवता तत्वानुसंधान रूपं अतः नमस्कार रूपे मंगले अंतर्भवति किञ्च अखंडं सच्चिदानन्दं इत्यादि मंगलाचरणं करोति ग्रंथकारः आत्मानं आश्रये आत्मानं इति इदं विशेषवाचकं पदं तं आत्मानं आश्रये अनुसंदधे इति अन्वयः अन्यानि पदानि विशेषणानि भवन्ति क्रमेण दर्शयिष्यामः यद्यपि ग्रंथकरणादि कार्यारंभे गणेश सरस्वत्यादि देवता भेदं विघ्न विघात विद्यास्फूर्ति प्रदत्वेन प्रसिद्धं अनुसंधानं कुर्वन्ति शिष्टा अत्र प्रश्नः तर्हि श्री गणेशस्य नमस्कारः कर्तुं शक्यते सरस्वत्याः नमस्कारः कर्तुं शक्यते तेन गणेश सरस्वत्यादि देवतानां प्रार्थनया विघ्नविघातः भवति विद्यास्फूर्तिश्च भवति अतः गणेशं वा सरस्वतीं वा नमस्कुर्वन्ति ग्रन्थादौ अन्ये ग्रन्थकाराः तथापि अयं ग्रन्थकारः आत्मानम् अनुसन्दधे इत्याह तथापि एष उह्येव सर्वे देवाः इति श्रुतेः आत्मन एव सर्वदेवतात्मक सर्व देवतात्मकत्व अवगमात् आत्मानुसंधाने सति सर्वदेवतानुसंधानं संभवति इति मन्यते ग्रंथकारः श्रुतिरस्ति एष उह्येव सर्वे देवा योयं वेदांत प्रतिपाद्यः परमात्मा अयमेव बहुभिः अन्यैः देवता रूपैः विराजते अतः अन्यत् यद्वा देवता रूपं भवतु गणेश सरस्वत्यादि रूपं तत्सर्वं अस्यैव परमात्मनः रूपविशेषः इति कारणेन अस्य परमात्मनः स्मरणे सति सर्वे अन्ये देवाः स्तुताः भवन्ति इत्याशयेन सर्वदेवता रूपेण विद्यमानं इदं ब्रह्मतत्त्वं तस्य अनुसंधानं करोति ग्रंथकारः सर्वदेवतात्मकत्व अवगमात् आत्मानुसंधाने सति सर्वदेवतानुसंधानं आत्मा यदि अनुसंधीयते स्मर्यते तर्हि सर्वेपि देवाः स्तुताः भवन्ति यतः तत्तद्देवतारूपेण अयमेव परमात्मा संस्थितः तस्मात् एवं मन्यमानः ग्रंथकारः आत्मानम् अनुसंधदे इत्याह आत्मानं विशुद्धचिद्रूपं त्वंपदलक्ष्यं तुरीयं आश्रये आत्माकः दार्शनिकाः आत्माकः इत्यत्र अवश्यं विप्रतिपद्यन्ते देहः इन्द्रियाणि प्राणाः इत्येवं वेदान्तरीत्या आत्मा तु विशुद्धचिद्रूपं विशुद्ध आरोपित सर्व धर्मविशेषवर्जितः केवलः यः चिद्रूपः तम् आत्मानं त्वं पदलक्ष्यं तत्त्वमसि वाक्ये त्वं पदं श्रूयते त्वं पदार्थः जीवः अयं त्वं पदार्थस्य लक्ष्यार्थः अयमेव भवति त्वं पदस्य लक्ष्यार्थः विशुद्धचैतन्यमात्रं तं तं त्वं पदार्थं तुरीयः इत्युच्यते कुतः विश्वतैजसप्राज्ञभेदेन त्रिविधः आत्मा तत्र तेषाम् अपारमार्थिकत्वात् पारमार्थिकस्तु एक एव आत्मा स एव तुरीयः चतुर्थः केवलः आत्मा तम् आत्मानम् आश्रये शास्त्राचार्य प्रसादाभिव्यक्तम् अनुसन्दधे शास्त्रेण आचार्येण च आचार्यप्रसादात् आचार्यः प्रसन्नः भूत्वा शास्त्रवाक्यद्वारा शिष्यम् अनुगृह्णाति अतः आचार्यप्रसादेन अभिव्यक्तम् आत्मानम् आचार्यप्रसादेन योऽयं वेदान्तप्रतिपाद्यः आत्मा सः स्फुटं प्रकाशितो भवति अतः तम् अनुसन्दधे अस्य आत्मनः
तत्पदलक्ष्य परमात्मना अनन्यत्वं वाक्यार्थं कथयितुं तत्पदार्थं शोधयति अखंड सच्चिदानंद विधि। केवलं त्वं पदार्थ ज्ञानेन शास्त्रं परिसमाप्तं न भवति। त्वं पदार्थः योऽयं जीवः अयं त्वं पदार्थः तत्पदार्थः परमात्मा एव। एवञ्च आत्मनः प्रतिपादनं शास्त्रस्य लक्ष्यं न। नवा जगत्कारणत्वादिरूपेण विद्यमानं यद् ब्रह्म तस्य प्रतिपादनमपि शास्त्रस्य लक्ष्यं न। किन्तु योऽयं त्वं पदार्थः जीवः सर्वलोकप्रसिद्धः तत्तत् जनानुसारं तेन तेन रूपेण प्रसिद्धः किन्तु प्रसिद्धः सर्वे आत्मानं जानन्ति। अस्य त्वं पदार्थभूतस्य जीवस्य तत्पदार्थेन सह अभेदः वक्तव्यः। त्वं पदार्थ तत्पदार्थयोः अभेदः अयमेव शास्त्रस्य प्रतिपाद्यो विषयः। अतः ये मङ्गलं कुर्वन्ति ग्रन्थकाराः ते एतादृशं सूक्ष्मं विषयम् एकेन पदेन पदद्वयेन वा अथवा बहुभिः पदैर्वा सूक्ष्मं विषयं सूचयन्ति, सर्वं कण्ठतः न वदन्ति। कथं सूचयन्ति प्रकृते इति चेत् तत्र आत्मानं त्वं पदार्थम् इति प्रागुक्तं। योऽयं त्वं पदार्थः आत्मा अयं शास्त्रे प्रसिद्धः यः परमात्मा अखण्डः सच्चिदानन्दरूपः तद्रूप एवायम्। एवञ्च त्वं पदार्थ तत्पदार्थयोः शास्त्रप्रतिपाद्यम् अभेदं सूचयितुम् अग्रे अखण्ड सच्चिदानन्दम् इत्यादि पदानि निमेषितानि। तत्र आनन्दादयः प्रधानस्य इति न्यायेन सत्यं ज्ञानमनन्तं ब्रह्म विज्ञानमानन्दं ब्रह्म इति श्रुत्योः परस्परैकवाक्यताम् अभिप्रेत्य अखण्डेत्यादिभिः आनन्दपदस्य समासः। अखण्डसच्चिदानन्दस्वरूपः अयम् आत्मा। अत्र श्रुतौ इयं श्रुतिः प्रसिद्धा वर्तते, सत्यं ज्ञानमनन्तं ब्रह्म, ब्रह्मणः स्वरूपलक्षणपरमिदं वाक्यम् इति प्रसिद्धम्। किन्तु अस्मिन् वाक्ये ब्रह्मणः सत्यस्वरूपत्वम् उक्तम्, एवं ज्ञानरूपत्वमपि उक्तं, किन्तु आनन्दवाचकं पदम् अस्मिन् श्रुतिवाक्ये नास्ति। किन्तु यथा सत्यं यथा वा ज्ञानं तथैव आनन्दोऽपि ब्रह्मणः स्वरूपम्। किन्तु तत्स्वरूपवाचकं पदम् अस्मिन् वाक्ये नास्ति, तर्हि किं कर्तव्यं? तत्र ब्रह्मसूत्रकारः आह आनन्दादयः प्रधानस्य ब्रह्मणः, शास्त्रे ब्रह्मैव प्रधानं, तस्य यावन्तः विशेषाः तत्तच्छाखायाम् उक्ताः, क्वचित् शाखायां सत्यरूपत्वम् उक्तं, क्वचित् ज्ञानरूपत्वं, क्वचिदानन्दरूपत्वं, क्वचित् सर्वमपि, एवञ्च सर्व उपनिषद्वाक्येषु प्रतिपाद्यः आत्मा अयं सच्चित् आनन्दस्वरूपः। सर्वस्मिन्नपि वाक्ये सर्वस्य पदस्य अभावेऽपि सर्वेषाम् उपनिषद्वाक्यानाम् एकार्थपरत्वात् सच्चित् आनन्दरूपः आत्मा इति तत्र निर्धारितम्। अतः अत्र प्राधान्येन वाक्यद्वयं स्वीकृतम्, एकं तु सत्यं ज्ञानमनन्तं ब्रह्म इति, अपरं विज्ञानमानन्दं ब्रह्म इति बृहदारण्यकोपनिषदि विद्यमानं वाक्यं प्रागुक्तं तैत्तिरीयश्रुतौ वर्तते। अनयोः श्रुत्योः परस्पर एकवाक्यताम् विप्रेत्य एकार्थप्रतिपादकत्वं वर्तते अनयोः श्रुत्योः। अतः अखण्डेत्यादिभिः आनन्दपदस्य समासः अखण्डसच्चिदानन्दम् इति। अखण्डशब्दः अनन्तपदपर्यायः। प्रागुक्तायां श्रुतौ सत्यं ज्ञानम् अनन्तम् इति पदं वर्तते। तत्र विद्यमानस्य अनन्तपदस्य अर्थः ग्रन्थकारेण अखण्डपदेन सूचितः। अतः अखण्डशब्दः अनन्तपदपर्यायः, एवञ्च अखण्डं खण्डरहितं, तस्मिन्नेव अर्थे श्रुतौ अनन्तपदं वर्तते। अतः अखण्डम् इत्यस्य अनन्तम् इत्यर्थः, अन्तः परिच्छेदः, एवञ्च अनन्तं परिच्छेदरहितम् अपरिच्छिन्नम् इत्यर्थः। स च अविद्याध्यस्तदेशकालवस्तुभ्यः परमात्मनः परिच्छेदं व्यावर्तयत्येव नञ्
पदयोगात् अखंड शब्द सच अखंड शब्द अविद्याध्यस्त देशकाल वस्तुभ्य अविद्यया अध्यस्ताः देशकालादयः यावन्तः ब्रह्मभिन्नाः ते सर्वे तेभ्यः परमात्मनः परिच्छेदं व्यावर्तयति देशकालादिभिः देशतः कालतः वस्तुतः इति त्रिविधः परिच्छेदः लोके भूतभौतिकपदार्थेषु विद्यमानः ब्रह्मणि नास्ति ब्रह्म देशकालवस्तु परिच्छेदरहितः किन्तु लोके सर्वेषु पदार्थेषु इमे परिच्छेदाः इमे अन्ताः सन्ति इति कारणेन ब्रह्मण्यपि तेषां प्रसक्तिर्जाता तं प्रसक्तं परिच्छेदं व्यावर्तयति अखण्डम् अथवा अनन्तम् इति पदम् एवञ्च अनन्तं नञ् पदं वर्तते नञ् पदयोगात् एवञ्च अन्तः यस्य नास्ति तत् अनन्तम् अथवा प्रकृते अखण्डशब्दः वर्तते खण्डः यस्य नास्ति तत् अखण्डम् तदुक्तं तत्रानन्तो तत्रानन्तोऽन्तवद्वस्तु व्यावृत्तैव विशेषणम् इति श्रुतौ सत्यं ज्ञानमनन्तं ब्रह्म इत्युक्तम् इमानि त्रीणि ब्रह्मणः विशेषणानि सत्यं ब्रह्म ज्ञानं ब्रह्म अनन्तं ब्रह्म किन्तु अत्र पदद्वयस्य अन्यस्य पदस्य च कश्चन विशेषः वर्तते सत्यपदं वा ज्ञानपदं वा ब्रह्मणः स्वरूपं समर्पयति सत्यस्वरूपं ब्रह्म ज्ञानस्वरूपं ब्रह्म इति किन्तु अनन्तपदं तु स्वरूपं न समर्पयति तर्हि किं करोति प्राप्तम् अन्तं परिच्छेदं व्यावर्तयति अयं विषयः वार्तिककारे उक्तः तत्रानन्तः तत्र नाम श्रुतिवाक्ये अनन्तः अन्तवद्वस्तु व्यावृत्त्या एव विशेषणम् अन्तवत् यद् अन्यद्वस्तु ब्रह्मभिन्नं तस्मात् ब्रह्म व्यावर्तयति स्वरूपं न समर्पयति अनन्तपदम् इतराणि तु पदानि स्वार्थ अपरित्यागेनैव स्वविरोध्यर्थ व्यावृत्तं ब्रह्म लक्षयन्ति इतराणि पदानि इत्युक्तौ सत्यपदं वर्तते एवम् अत्रैव श्रुतौ ज्ञानपदमस्ति श्रुत्यन्तरे आनन्दपदमस्ति इमानि तु पदानि स्वार्थ अपरित्यागेनैव स्वार्थं समर्पयन्ति अर्थात् सत्यस्वरूपं ज्ञानस्वरूपम् आनन्दस्वरूपम् इति स्वार्थः यः सत्यादिरूपः तत्स्वरूपं ब्रह्म इति वदन्तः तेन सहैव अपरमपि कार्यं कुर्वन्ति स्वविरोध्यर्थव्यावृत्तं ब्रह्म स्वविरोध्यर्थः यः भवति तस्मात् ब्रह्म भिन्नम् इति ज्ञापयन्ति यथा सत्यं ब्रह्म इत्यस्य कोऽर्थः ब्रह्म न अनृतम् एवं ज्ञानं ब्रह्म इत्यस्य कोऽर्थः ज्ञानस्वरूपं ब्रह्म इति तु अर्थः विद्यते एव तेन सह ब्रह्म न अचेतनं न जडम् इति अचेतनाद्वस्तुनः ब्रह्म व्यावर्तयति इति अनयोः पदयोः अयं विशेषः अतः अनृतजडविरोधि अनृतजडविरोधि ब्रह्म सत्यं न अनृतं ब्रह्म ज्ञानं न अचेतनं न जडम् इति तत्र कार्यद्वयं स्वार्थस्य प्रतिपादनं तेन सह इतरस्माद् व्यावृत्तिः तदुक्तं तदपि वार्तिककार्यैरुक्तं स्वार्थार्पणप्रणाड्या च परिशिष्टौ विशेषणं स्वार्थस्य अर्पणप्रणाड्याद्वारा स्वार्थम् अर्पयन्ति तद्वारा परिशिष्टौ अर्थात् अस्यां श्रुतौ सत्यशब्दः एवं ज्ञानशब्दश्च एतौ उभौ स्वार्थसमर्पणद्वारा ब्रह्मणः विशेषणं भवतः परिशिष्टौ सत्यज्ञानशब्दौ इत्यर्थः अखण्डमपि तदनृतं शून्यं वा स्यादित्यत आह सदिति एवञ्च आत्मनः एकं विशेषणमुक्तम् अखण्डं किन्तु अखण्डं सद्ब्रह्म अथवा
अखंडः योयं परमात्मा आत्मा तथापि तत् अनृतं शून्यं वा स्यात् पदस्य सार्थक्यं दर्शयन्ति सत्यं ब्रह्म अथवा प्रकृते अखंडं ब्रह्म इत्युक्तौ पुनः सच्चिदानन्दम् इति किमर्थम् सत् इति पदं किं करोति चित् पदं किं करोति कथं तयोः सार्थक्यम् इत्युक्तौ सत्पदस्य अभावे एवं स्यात् अनृतं शून्यं वा स्यात् ब्रह्म अनृतम् अथवा शून्यम् एवं पदार्थविभागः सद्रूपः परमात्मा अथवा सद्रूपं ब्रह्म अनन्तरं प्रपञ्चः मिथ्या शशविषाणादिकम् असत् सत् ब्रह्म असत् शशविषाणादिकं प्रपञ्चः कीदृशः न सत् न सन् न वा असन् सदसद्भ्याम् अनिर्वाच्यः अयं प्रपञ्चः अनिर्वचनीयः मिथ्या एवञ्च ब्रह्मसद्रूपं न तु अनृतं न तु मिथ्या न वा शून्यम् इति वक्तुम् अखण्डपदानन्तरं पदान्तरं वर्तते सत् इति सदिति सत् अनृतशून्यव्यावृत्तम् अनृतादपि व्यावृत्तं ब्रह्म अनृतं नाम मिथ्या प्रपञ्चः अयं तस्माद्व्यावृत्तं तस्माद्भिन्नं पुनश्च शून्यादपि भिन्नं बौद्धाः शून्यमेव परमार्थः इति कथयन्ति किन्तु शून्यस्य प्रतीतिरेव भवितुं नार्हति इति वेदान्तशास्त्रे तस्य निराकरणं क्रियते ब्रह्म न शून्यं सर्वेषामपि येन केनचिद् रूपेण ब्रह्म प्रतीतिविषयो भवति अतः ब्रह्म न शून्यं न वा अनृतं किन्तु तस्माद् भिन्नं कीदृशं तर्हि तत् सद्रूपं क्वचित् सत्यम् इत्युच्यते क्वचित् सत् इत्युच्यते नास्ति अनयोः भेदः अनृतशून्यव्यावृत्तं बाधाभावोपलक्षित स्वरूपसत्ता सत्तात्मकम् इति यावत् तस्य विवरणं कुर्वन्ति बाधाभावोपलक्षितं यत् स्वरूपसत्तात्मकं ब्रह्मभिन्नस्य सर्वस्यापि प्रपञ्चस्य बाधो वर्तते प्रातिभासिकस्य पदार्थस्य व्यवहारदशायामेव बाधः व्यावहारिकपदार्थानां तु परमार्थदशायां बाधः किन्तु एकं वस्तु वर्तते यस्य कदापि बाधो नास्ति त्रिष्वपि कालेषु बाधो नास्ति त्रिकालेष्वपि बाधाभावः त्रिकाल अबाध्यं तत् तत् किं तत् ब्रह्मैव अतः बाधाभावोपलक्षितस्वरूपसत्तात्मकं सत्ता एव सत् इत्युक्तौ सतः भावः अथवा सतः धर्मः सत्ता इति अर्थः न सत्ता सत् अनयोरभेदः सद्रूपमेव ब्रह्म क्वचित् सत्ता इत्यपि उच्यते एवञ्च सत्तास्वरूपं सद्रूपं वा ब्रह्म बाधाभावोपलक्षितं बाधाभावः उपलक्षणं भवति कथं ब्रह्मणः बाधो नास्ति तर्हि बाधरहितं बाधाभावविशिष्टम् इत्यर्थः स्यात् किन्तु यदा बाधाभावः विशेषणं स्यात् तर्हि बाधाभावस्यापि विशेषणत्वेन विद्यमानत्वा निर्विशेषं ब्रह्म न सिद्ध्येत् शास्त्रप्रतिपाद्यं तु ब्रह्म निर्विशेषं तर्हि बाधाभावः अस्ति न वा इति चेत् विशेषणत्वेन नास्ति उपलक्षणतया वर्तते उपलक्षणं तु अवश्यं लक्षस्वरूपे भवेदिति नान्यं तत्र प्रसिद्धम् उदाहरणं भवति काकोपलक्षितं देवदत्तगृहम् अथवा काकवद्देवदत्तगृहम् इत्युच्यते यथा तत्र काकस्य स्थितिः न नियता काकस्य उड्डीय अन्यत्र गमनेपि गृहस्य स्वरूपं तु किमपि नापयति तद्वत् बाधाभावः ब्रह्मणि विशेषणत्वेन न तिष्ठति तथापि ब्रह्मस्वरूपं तु नापयति तत् तथैव तिष्ठति अतः उपलक्षणम् अवश्यं विशेष्यकालपर्यन्तं तिष्ठेदिति नियमस्य अभावात् अत्र बाधाभावः उपलक्षणतया निवेशितः अग्रे ब्रह्मणोऽपि अनृतत्वे निरधिष्ठान आरोपप्रसङ्गात् किमर्थं ब्रह्म न अनृतं यथा प्रपञ्चः मिथ्या इत्युच्यते तद्वत् ब्रह्मापि मिथ्या भवतु इति शङ्का स्यात्
तत्तथा न ब्रह्म मिथ्या भवितुं नार्हति कुतः सर्वोपि अयं प्रपंचः मिथ्या मिथ्या पदार्थः किञ्चित् अधिष्ठानम् अपेक्षते यथा लोके आरोपितः रजत पदार्थः अधिष्ठान रूपेण शुक्तिम् अपेक्षते शुक्तिरूप अधिष्ठानस्य अभावे रजतस्य प्रतीतिरेव न भवति एवमेव उदाहरणान्तरं प्रसिद्धं वर्तते रज्जुरूपस्य अधिष्ठानस्य अभावे सर्पस्य प्रतीतिरेव न जायते अतः इयं व्याप्तिः यः यः आरोपः सः साधिष्ठानः अधिष्ठानं विना आरोपो न जायते अतः प्रपञ्चः आरोपितः भवितुमर्हति ब्रह्मरूपस्य अधिष्ठानस्य विद्यमानत्वात् किन्तु ब्रह्म यदि प्रपञ्चवत् ब्रह्मापि मिथ्या स्यात् तर्हि इदानीं मिथ्याभूतस्य प्रपञ्चस्य अधिष्ठानस्यैव अभावात् यतः अधिष्ठानमपि मिथ्या तर्हि सर्वस्य मिथ्यात्वे अधिष्ठानस्यैव अभावात् निरधिष्ठानभ्रमः अङ्गीकर्तव्यः स्यात् इदन्तु लोकानुभवविरुद्धं कस्यचिदपि अभावे कोऽपि भ्रमः न जायते किञ्चित् वस्तु वर्तते येन रूपेण वर्तते तेन रूपेण न ज्ञायते तदा तस्मिन् वस्तुनि अर्थात् सामान्यरूपेण ज्ञाते विशेषरूपेण अज्ञाते आरोपः जायते तस्मात् एतादृशस्य प्रपञ्च आरोपस्य अधिष्ठानतया सत्यं ब्रह्म अङ्गीकरणीयं निरधिष्ठान आरोपप्रसङ्गः भवति तर्हि शून्यं ब्रह्म इति कुतो नोच्यते शून्यस्य ससाक्षिकत्वे तु सर्वशून्यवाद अनुपपत्तेः असाक्षिकत्वे तदसिद्धेः स्वप्रकाशत्वे च ब्रह्मण एव नामान्तरत्वापत्तेः न ब्रह्म अनृतं शून्यं वा इत्यर्थः ब्रह्म शून्यं कुतो न इति चेत् तत्र उच्यते शून्यमिति कथं ज्ञातम् शून्यम् इदानीम् आत्मा वर्तते कुतः अस्ति सर्वेषामपि अनुभवः वर्तते अहमस्मि इति सर्वेषाम् अहमनुभवे प्रकाशमानतया ब्रह्म अस्ति तत्र विवादः भवतु सः कीदृशः किं स्वरूपः इत्यत्र किन्तु सर्वेषाम् अनुभवे आत्मा इति कश्चित् पदार्थः वर्तते यदि अस्य आत्मनः अनङ्गीकारः तर्हि शून्यमिति उच्यते शून्यमिति कथं ज्ञातं केन वा ज्ञातं तदा उच्यते तदा ससाक्षिकत्वे इति प्रथमः पक्षः उच्यते शून्यमपि कश्चित् जानाति सर्वस्यापि पदार्थस्य ज्ञाता भवति साक्षी तत्र अन्तःकरण तद्धर्मान् साक्षात् जानाति इन्द्रियादिद्वारा अन्यज्जानाति तादृशः साक्षी साक्षिभूतः आत्मा वर्तते तद्वदत्रापि कश्चित् साक्षी यदि अङ्गीक्रियेत तर्हि सर्वशून्यवाद अनुपपत्तिः शून्यमपि साक्षिणा ज्ञायते चेत् तर्हि सर्वं शून्यम् इति प्रतिज्ञा भग्ना असाक्षिकत्वे तु न शून्यस्य कोऽपि ज्ञातृत्वेन साक्षी नास्ति इति यदि उच्यते तर्हि शून्यस्य सिद्धिः ज्ञानमेव न भवति तर्हि शून्यस्य अन्यस्य अपेक्षा नास्ति स्वयमेव प्रकाशते शून्यम् इति यद्युच्यते तर्हि ब्रह्मण एव नामान्तरत्वापत्तिः सर्वोऽपि प्रपञ्चः शून्ये आरोपितः तच्च शून्यं स्वयं प्रकाशते इत्युक्तौ वेदान्तप्रतिपाद्यस्य ब्रह्मण एव शून्यमिति नामान्तरं दत्तं स्यात् कुतः तथैव खलु ब्रह्मशास्त्रे प्रतिपाद्यते ब्रह्म स्वप्रकाशं तस्मिन् स्वप्रकाशे ब्रह्मणि सर्वम् आरोपितम् इत्येव वेदान्तसिद्धान्तः तर्हि शून्यम् इत्युक्त्वा किं वा कृतं भवति वेदान्तप्रतिपाद्यं यद् ब्रह्म तस्यैव नामान्तरम् उक्तं भवति अतः ब्रह्म प्रागुक्तरीत्या न अनृतं न वा शून्यम् अखण्डं सदपि तत् तमोवत् जडं किं न स्यादित्यत आह चिदिति सच्चिदानन्दरूपः आत्मा तत्र सत्पदस्य व्याख्या कृता चिदिति अनन्तरं विद्यते चित् इत्यस्य कोऽर्थः चिज्ज्ञानं ज्ञप्तिरिति पर्यायः चित् ज्ञानं ज्ञप्तिः अवबोधः चैतन्यम् एते सर्वे
समानार्थका भवन्ति। श्रुतौ ज्ञानं ब्रह्म इति सामानाधिकरण्यात् इति अन्यः कश्चन विषयः उच्यते। अर्थात् चिद्रूपः आत्मा अथवा चिद्रूपं ब्रह्म इत्युक्ते सति तत्र इतरेषां विवादो भवति, कथं चिद्रूपः आत्मा इति। अतः मतान्तरनिरासपूर्वकम् अनन्तरं स्वीयं पक्षं ग्रन्थकारः स्थापयति। अस्तु, एतावता अद्य समापयामः। मङ्गलश्लोकं वदामः। अखण्डं सच्चिदानन्दम् अवाङ्मनसगोचरम् आत्मानमखिलाधारम् आश्रयेऽभीष्टसिद्धये। हरिः ओम्।